महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुकुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्।
दशनोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसन्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं
सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदान्तवेद्यं दुरापं सुगमनं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसन्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्त्येव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदान्तवेद्यं दुरापं सुगमनं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसन्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले
निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभौ व्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत् महानीलमेघातिभाव्यं सुहासं शिवं ब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदवेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसन्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभौ व्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत् महानीलमेघातिभाव्यं सुहासं शिवं ब्रह्मदेव
भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णुपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे
चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं। कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवं ब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदवेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसन्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं। कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवं ब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्।
रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयात्येव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः संस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्।
चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदवेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्
रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयात्येव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तरन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्।
चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम् रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम् यशोदादिसल्लालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम् कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र दैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम् गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम् चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम् गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम् अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्
रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं भजे राधिकावल्लभं कृष्णचन्द्रम्। यशोदादिसंलालितं पूर्णकामं दशोरजनं प्राकृतस्थस्वरूपं दिनान्ते समायान्तमेकान्तभक्ते भजे राधिकावल्लभं कृष्णचन्द्रम्। कृपादृष्टिसम्पातसिक्तस्वकुञ्जं तदन्तस्थितस्वीयसम्यग्दशादं पुनस्तत्र तैस्यत्कृतैकान्तलीलं भजे राधिकावल्लभं कृष्णचन्द्रम्। गृहे गोपिकाभिर्धुते चौर्यकाले तदश्नोश्च निक्षिप्य दुग्धं चलन्तं तदा तद्वियोगादिसम्पत्तिकारं भजे राधिकावल्लभं कृष्णचन्द्रम्। चलत्कौस्तुभव्याप्तवक्षप्रदेशं महावैजयन्तीलसत्पादयुग्मं सुपुस्तूरिकादीप्तफालप्रदेशं भजे राधिकावल्लभं कृष्णचन्द्रम्। गवां दोहने दृष्टराधामुखाब्जं तदानीं च तन्मेलनव्यग्रचित्तं समुत्पन्नतन्मानसैकान्तभावं भजे राधिकावल्लभं कृष्णचन्द्रम्। अतः कृष्णचन्द्राष्टकं प्रेमयुक्तः पठेत् कृष्णसान्निध्यमाप्नोति नित्यं कलौ यः स संसारदुःखातिरिक्तं प्रयान्तेव विष्णोपदं निर्भयं तत्। महानीलमेघातिभाव्यं सुहासं शिवब्रह्मदेवादिभिः सस्तुतं च रमामन्दिरं देवनन्दापदाहं भजे राधिकावल्लभं कृष्णचन्द्रम्। रसं वेदान्तवेद्यं दुरापं सुगम्यं तदीयादिभिर्दानवग्नं चलत्कुण्डलं सोमवंशप्रदीपं